श्रीनरनारायणस्तोत्रम्। अप्सरस ऊचुः पश्यामनादिं तव देवनान्तं न मध्यमव्याकृतरूपपारं परायणं त्वा जगतामनन्तं नतः स्म नारायणमात्मभूतं महीदिवं वायुजलाग्नयस्त्वं शब्दादिरूपश्च परापरात्मन् त्वत्तो भवत्यच्युत सर्वमेतद् भेदरूपोऽसि विभो त्वमेभिः द्रष्टासि रूपस्य रसस्य वेत्ता श्रोता च शब्दस्य हरे त्वमेकः स्पृष्टा भवान् निःस्पृशवतोऽखिलस्य घ्रातासि गन्धस्य पृथक् शरीरे सुरेषु सर्वेषु न सोऽस्ति कश्चिन् मनुष्यलोके च न सोऽस्ति कश्चित् पश्वादिवर्गे च न सोऽस्ति कश्चित् योनांशभूतस्तव देवदेव ब्रह्माद्युपेन्द्रप्रमुखानि सौम्येश इन्द्राग्निरूपाणि च वीर्यवस्सु रुद्रान्तकादीनि च रौद्रवस्सु रूपेषु रूपाणि तवोत्तमानि समुद्ररूपं तव धैर्यवस्सु तेजस्वी रूपेषु रविस्तथाग्निः क्षमाधनेषु क्षितिरूपमग्र्यं रूपं तवाग्र्यं बलवस्सु वायुः मनुष्यरूपं तव राजसेषु मूढेषु सर्वेश्वरपादपोषे दर्पान्वितेष्वच्युतदानवस्त्वं सनस्सु जातश्च विवेकवस्सु रसस्वरूपेण जले स्थितोऽसि गन्धस्वरूपो भवतो धरित्र्यं दृश्यस्वरूपश्च हुताशने त्वं स्पर्शस्वरूपो भगवान् समीरे शब्दात्मकं ते नभसे स्वरूपं मन्तव्यरूपो मनसे प्रभो त्वं बोधव्यरूपश्च विभो त्वमेकः सर्वत्र सर्वेश्वर सर्वभूतः पश्याम ते नाभिसरोजमध्ये ब्रह्माण्डमेतं च हरं भ्रुकूट्यं तत्राश्विनौ कर्णमतौ समस्ता लवस्थितान् बाहुषु लोकपालान् घ्राणे नीलं नेत्रगतौ रवीन्दो जिह्वां च तेनाथ सरस्वतीयं पादौ धरित्रीं जठरं समस्तां लोकान् हृषीकेश विलोकयामः जङ्घे वियत्पादकराङ्गुलीषु पिशाचरक्षो रगसिद्धसङ्घान् पुंस्त्वे प्रजानां पतिरोष्ठयुग्मे प्रतिष्ठितास्ते क्रतवः समस्ताः सर्वेष्टयस्ते दशनेषु देवा दंष्ट्राशु विद्या भवतश्चतस्रः रोमस्वशेषास्तव देवसङ्घा विद्याधरानाथ कराङ्घ्रिरेखाः साङ्घाः समस्तास्तव देववेदाः समास्थिता बहुषु सन्धिभूताः वराहरूपं धरणीधृतस्ते नृसिंहरूपं च सटाकरालं पश्याम ते वाजिशिरस्तथोच्चैस्त्रिविक्रमेयश्च तवाप्रमेयः अमी समुद्रास्तव देवदेहे मेर्वादयः शैलवरास्तवामी इमाश्च गङ्गाप्रमुखाः स्रवत्यो द्वीपान्यशेषाणि वनानि चैव स्तुवन्ति चैते मुनयस्तवेश देहे स्थितास्त्वन्महिमानमग्र्यं त्वामीशितारं जयतामनन्तं यज्ञेशमर्चन्ति च यज्विनोमि त्वत्तो न सौम्यं जगतीह किञ्चित् त्वत्तो न रौद्रं च समस्तमूर्ते त्वत्तो न शीतं न च केशभूषणं सर्वस्वरूपातिशयी त्वमेकः प्रसीद सर्वेश्वर सर्वभूता सनातनात्मन् परमेश्वरेश त्वन्मायया मोहितमानसाभिर्यत्ते पराद्धं तदिदं क्षमस्व किं वा पराद्धं तव देवमूढैर्यन्मायया नो हृदयं तथापि पापावशं किं प्रणतार्तिहारिन् मनोहिनो विङ्कलतामुपैति न ते पराद्धं यदि वा पराद्धा मस्माभिरुन्मार्गविवर्तनीभिः
तच्छम्यतां सृष्टिकरस्तवैव देवापराधं सृजतो विवेकान्। नमो नमस्ते गोविन्द नारायण जनार्दन त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो। ततोऽनन्तनमस्तुभ्यं विश्वात्मन् विश्वभावन त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो। नमो नमस्ते वैकुण्ठ श्रीवत्साङ्काब्जलोचन वरेण्ययज्ञपुरुष प्रजापालक वामन। नमोऽस्तु तेऽब्जनाभाय प्रजापतिकृते हरे त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो। संसारार्णवपोताय नमस्तुभ्यमधोक्षज त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो। नमः परस्मै श्रीशाय वासुदेवाय वेधसे स्वेच्छया गुणभोक्तृत्वे सर्गान्तस्थितिकारिणे उपसंहर विश्वात्मन् रूपमेतत्समन्ततः वर्धमानं ननो द्रष्टुं समर्थं चक्षुरीश्वर प्रलयाग्निसहस्रस्य समादीप्तिस्तवाच्युत प्रमाणेन दिशो भूमिर्गगनं च समावृतं न विद्मः क्वनु वर्तामो भवान्नैवोपलक्ष्यते सर्वं जगदिहैकस्थं पिण्डितं लक्ष्यामहे किं वर्णयामो रूपं ते किं प्रमाणमिदं हरे माहात्म्यं किन्तु ते देव जिह्वायायन्न गोचरं वक्त्राणामयुतेनापि बुद्धिनामयुतायुतैः गुणानां वर्णनं नाथ तव वक्तुं न शक्यते तदेतद्दर्शितं रूपं प्रसादः परमः कृतः छन्दतो जगतामीश तदेतदुपसंहर। शौनक उवाच इत्येवं संस्तुतस्ताभिरप्सरसोभिर्जनार्दनः दिव्यज्ञानोपपन्नानां तासां प्रत्यक्षमीश्वरः विवेश सर्वभूतानि स्वैरंशैर्भूतभावनः। अप्सरस ऊचुः पश्यामनादिं तव देवनान्तं न मध्यमव्याकृतरूपपारं परायणं त्वा जगतामनन्तं न तस्मनारायणमात्मभूतं महीदिवं वायुजलाग्नयस्त्वं शब्दादिरूपश्च परापरात्मन् त्वत्तो भवत्यच्युत सर्वमेतद् भेदरूपोऽसि विभो त्वमेभिः द्रष्टासि रूपस्य रसस्य वेत्ता श्रोता च शब्दस्य हरे त्वमेकः स्पृष्टा भवान् निःस्पृशवतोऽखिलस्य घ्रातासि गन्धस्य पृथक् शरीरे सुरेषु सर्वेषु न सोऽस्ति कश्चिन् मनुष्यलोके च न सोऽस्ति कश्चित् पश्वादिवर्गे च न सोऽस्ति कश्चित् योनांशभूतस्तव देवदेव ब्रह्माद्युपेन्द्रप्रमुखानि सौम्येश इन्द्राग्निरूपाणि च वीर्यवस्सु रुद्रान्तकादीनि च रौद्रवस्सु रूपेषु रूपाणि तवोत्तमानि समुद्ररूपं तव धैर्यवस्सु तेजस्वी रूपेषु रविस्तथाग्निः क्षमाधनेषु क्षितिरूपमग्र्यं रूपं तवाग्र्यं बलवस्सु वायुः मनुष्यरूपं तव राजसेषु मूढेषु सर्वेश्वरपादपोषे दर्पान्वितेष्वच्युतदानवस्त्वं सनत्सु जातश्च विवेकवत्सु रसस्वरूपेण जले स्थितोऽसि गन्धस्वरूपो भवतो धरित्र्यं दृश्यस्वरूपश्च हुताशने त्वं स्पर्शस्वरूपो भगवान् समीरे शब्दात्मकं ते नभसे स्वरूपं मन्तव्यरूपो मनसे प्रभो त्वं बोधव्यरूपश्च विभो त्वमेकः सर्वत्र सर्वेश्वर सर्वभूतः पश्याम तेनाभिसरोजमध्ये ब्रह्माण्डमेतं च हरं भ्रुकोट्यं तत्राश्विनौ कर्णमतौ समस्ता लवस्थितान् बाहुषु लोकपालान्
घ्राणे नीलं नेत्रगतौ रवीन्दो जिह्वां च तेनाथ सरस्वतीयं पादौ धरित्रीं जठरं समस्तां लोकान् हृषीकेश विलोकयामः जङ्घे वियत्पादकराङ्गुलीषु पिशाचरक्षो रगसिद्धसङ्घान् पुंस्त्वे प्रजानां पतिरोष्ठयुग्मे प्रतिष्ठितास्ते क्रतवः समस्ताः सर्वेष्टयस्ते दशनेषु देवा दंष्ट्राशु विद्या भवतश्चतस्रः रोमस्वशेषास्तव देव सङ्घा विद्याधरानाथ कराङ्घ्रिरेखाः साङ्घाः समस्तास्तव देव वेदाः समास्थिता बहुषु सन्धिभूताः वराहरूपं धरणीधृतस्ते नृसिंहरूपं च सटाकरालं पश्याम ते वाजिशिरस्तथोच्चैस्त्रिविक्रमेयश्च तवाप्रमेयः अमी समुद्रास्तव देवदेहे मेर्वादयः शैलवरास्तवामी इमाश्च गङ्गाप्रमुखाः स्रवत्यो द्वीपान्यशेषाणि वनानि चैव स्तुवन्ति चैते मुनयस्तवेश देहे स्थितास्त्वन्महिमानमग्र्यं त्वामीशितारं जयतामनन्तं यज्ञेशमर्चन्ति च यज्विनोमि त्वत्तो न सौम्यं जगतीह किञ्चित् त्वत्तो न रौद्रं च समस्तमूर्ते त्वत्तो न शीतं न च केशभूषणं सर्वस्वरूपातिशयी त्वमेकः प्रसीद सर्वेश्वर सर्वभूता सनातनात्मन् परमेश्वरेश त्वन्मायया मोहितमानसाभिर्यत्ते पराद्धं तदिदं क्षमस्व किं वा पराद्धं तव देव मूढैर्यन्मायया नो हृदयं तथापि पापावशं किं प्रणतार्तिहारिन् मनोहिनो विङ्कलतामुपैति न ते पराद्धं यदि वा पराद्धमस्माभिरुन्मार्गविवर्तनीभिः तच्छम्यतां सृष्टिकरस्तवैव देवापराधं सृजतो विवेकान् नमो नमस्ते गोविन्द नारायण जनार्दन त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो ततोऽनन्तनमस्तुभ्यं विश्वात्मन् विश्वभावना त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो नमो नमस्ते वैकुण्ठ श्रीवत्साङ्काब्जलोचना वरेण्ययज्ञपुरुष प्रजापालकवामन नमोऽस्तु तेऽब्जनाभाय प्रजापतिकृते हरे त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो संसारार्णवपोताय नमस्तुभ्यमधोक्षज त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो नमः परस्मै श्रीशाय वासुदेवाय वेधसे स्वेच्छया गुणभोक्तृत्वे सर्गान्तस्थितिकारिणे उपसंहर विश्वात्मन् रूपमेतत्समन्ततः वर्धमानं ननो द्रष्टुं समर्थं चक्षुरीश्वर प्रलयाग्निसहस्रस्य समादीप्तिस्तवाच्युत प्रमाणेन दिशो भूमिर्गगनं च समावृतं न विद्मः क्वनु वर्तामो भवान्नैवोपलक्ष्यते सर्वं जगदिहैकस्थं पिण्डितं लक्ष्यामहे किं वर्णयामो रूपं ते किं प्रमाणमिदं हरे माहात्म्यं किन्तु ते देव जिह्वायायन्न गोचरं वक्त्राणामयुतेनापि बुद्धिनामयुतायुतैः गुणानां वर्णनं नाथ तव वक्तुं न शक्यते तदेतद्दर्शितं रूपं प्रसादः परमः कृतः छन्दतो जगतामीश तदेतदुपसंहर शौनक उवाच इत्येवं संस्तुतस्ताभिरप्सरसोभिर्जनार्दनः दिव्यज्ञानोपपन्नानां तासां प्रत्यक्षमीश्वरः विवेश सर्वभूतानि स्वैरंशैर्भूतभावनः अप्सरस ऊचुः
पश्यामनादिं तव देवनान्तं न मध्यमव्याकृतरूपपारं परायणं त्वा जगतामनन्तं न तस्मनारायणमात्मभूतं महीदिवं वायुजलाग्नयस्त्वं शब्दादिरूपश्च परापरात्मन् त्वत्तो भवत्यच्युत सर्वमेतद् भेदरूपोऽसि विभो त्वमेभिः द्रष्टासि रूपस्य रसस्य वेत्ता श्रोता च शब्दस्य हरे त्वमेकः स्पृष्टा भवान् निःस्पृशवतोऽखिलस्य घ्रातासि गन्धस्य पृथक् शरीरे सुरेषु सर्वेषु न सोऽस्ति कश्चिन् मनुष्यलोके च न सोऽस्ति कश्चित् पश्वादिवर्गे च न सोऽस्ति कश्चित् योनांशभूतस्तव देवदेव ब्रह्माद्युपेन्द्रप्रमुखानि सौम्येश इन्द्राग्निरूपाणि च वीर्यवस्सु रुद्रान्तकादीनि च रौद्रवस्सु रूपेषु रूपाणि तवोत्तमानि समुद्ररूपं तव धैर्यवस्सु तेजस्वी रूपेषु रविस्तथाग्निः शमाधनेषु क्षितिरूपमग्र्यं रूपं तवाग्र्यं बलवस्सु वायुः मनुष्यरूपं तव राजसेषु मूढेषु सर्वेश्वरपादपोषे दर्पान्वितेष्वच्युतदानवस्त्वं सनस्सु जातश्च विवेकवस्सु रसस्वरूपेण जले स्थितोऽसि गन्धस्वरूपो भवतो धरित्र्यं दृश्यस्वरूपश्च हुताशने त्वं स्पर्शस्वरूपो भगवान् समीरे शब्दात्मकं ते नभसे स्वरूपं मन्तव्यरूपो मनसे प्रभो त्वं बोधव्यरूपश्च विभो त्वमेकः सर्वत्र सर्वेश्वर सर्वभूतः पश्याम तेनाभिसरोजमध्ये ब्रह्माण्डमेतं च हरं भ्रुकोट्यं तत्राश्विनौ कर्णमतौ समस्ता लवस्थितान् बाहुषु लोकपालान् घ्राणे नीलं नेत्रगतौ रवीन्दो जिह्वां च तेनाथ सरस्वतीयं पादौ धरित्रीं जठरं समस्तां लोकान् हृषीकेश विलोकयामः जङ्घे वियत्पादकराङ्गुलीषु पिशाचरक्षो रगसिद्धसङ्घान् पुंस्त्वे प्रजानां पतिरोष्ठयुग्मे प्रतिष्ठितास्ते क्रतवः समस्ताः सर्वेष्टयस्ते दशनेषु देवा दंष्ट्राशु विद्या भवतश्च तस्रः रोमस्वशेषास्तव देवसङ्घा विद्याधरानाथ कराङ्घ्रिरेखाः साङ्घाः समस्तास्तव देववेदाः समास्थिता बहुषु सन्धिभूताः वराहरूपं धरणीधृतस्ते नृसिंहरूपं च सटाकरालं पश्याम ते वाजिशिरस्तथोच्चैस्त्रिविक्रमेयश्च तवाप्रमेयः अमी समुद्रास्तव देवदेहे मेर्वादयः शैलवरास्तवामी इमाश्च गङ्गाप्रमुखाः स्रवत्यो द्वीपान्यशेषाणि वनानि चैव स्तुवन्ति चैते मुनयस्तवेश देहे स्थितास्त्वन्महिमानमग्र्यं त्वामीशितारं जयतामनन्तं यज्ञेशमर्चन्ति च यज्विनोमि त्वत्तो न सौम्यं जगतीह किञ्चित् त्वत्तो न रौद्रं च समस्तमूर्ते त्वत्तो न शीतं न च केशभूषणं सर्वस्वरूपातिशयी त्वमेकः प्रसीद सर्वेश्वर सर्वभूता सनातनात्मन् परमेश्वरेश त्वन्मायया मोहितमानसाभिर्यत्ते पराद्धं तदिदं क्षमस्व किं वा पराद्धं तव देवमूढैर्यन्मायया नो हृदयं तथापि पापावशं किं प्रणतार्तिहारिन् मनोहिनो विङ्कलतामुपैति न ते पराद्धं यदि वा पराद्धा मस्माभिरुन्मार्गविवर्तनीभिः तच्छम्यतां सृष्टिकरस्तवैव देवापराधं सृजतो विवेकान्
नमो नमस्ते गोविन्द नारायण जनार्दन त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो ततोऽनन्तनमस्तुभ्यं विश्वात्मन् विश्वभावना त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो नमो नमस्ते वैकुण्ठ श्रीवत्साङ्काब्जलोचना वरेण्ययज्ञपुरुष प्रजापालकवामना नमोऽस्तु तेऽब्जनाभाय प्रजापतिकृते हरे त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो संसारार्णवपोताय नमस्तुभ्यमधोक्षज त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो नमः परस्मै श्रीशाय वासुदेवाय वेधसे स्वेच्छया गुणभोक्तृत्वे सर्गान्तस्थितिकारिणे उपसंहर विश्वात्मन् रूपमेतत्समन्ततः वर्धमानं ननो द्रष्टुं समर्थं चक्षुरीश्वर प्रलयाग्निसहस्रस्य समादीप्तिस्तवाच्युत प्रमाणेन दिशो भूमिर्गगनं च समावृतं न विद्मः क्वनु वर्तामो भवान्नैवोपलक्ष्यते सर्वं जगदिहैकस्थं पिण्डितं लक्ष्यामहे किं वर्णयामो रूपं ते किं प्रमाणमिदं हरे माहात्म्यं किन्तु ते देव जिह्वायायन्न गोचरं वक्त्राणामयुतेनापि बुद्धिनामयुतायुतैः गुणानां वर्णनं नाथ तव वक्तुं न शक्यते तदेतद्दर्शितं रूपं प्रसादः परमः कृतः छन्दतो जगतामीश तदेतदुपसंहर शौनक उवाच इत्येवं संस्तुतस्ताभिरप्सरसोभिर्जनार्दनः दिव्यज्ञानोपपन्नानां तासां प्रत्यक्षमीश्वरः विवेश सर्वभूतानि स्वैरंशैर्भूतभावनः अप्सरस ऊचुः पश्यामनादिं तव देवनान्तं न मध्यमव्याकृतरूपपारं परायणं त्वा जगतामनन्तं नतः स्म नारायणमात्मभूतं महीदिवं वायुजलाग्नयस्त्वं शब्दादिरूपश्च परापरात्मन् त्वत्तो भवत्यच्युत सर्वमेतद् भेदरूपोऽसि विभो त्वमेभिः द्रष्टासि रूपस्य रसस्य वेत्ता श्रोता च शब्दस्य हरे त्वमेकः स्पृष्टा भवान् निःस्पृशवतोऽखिलस्य घ्रातासि गन्धस्य पृथक् शरीरे सुरेषु सर्वेषु न सोऽस्ति कश्चिन् मनुष्यलोके च न सोऽस्ति कश्चित् पश्वादिवर्गे च न सोऽस्ति कश्चित् योनांशभूतस्तव देवदेव ब्रह्माद्युपेन्द्रप्रमुखानि सौम्येश इन्द्राग्निरूपाणि च वीर्यवस्सु रुद्रान्तकादीनि च रौद्रवस्सु रूपेषु रूपाणि तवोत्तमानि समुद्ररूपं तव धैर्यवस्सु तेजस्वी रूपेषु रविस्तथाग्निः शमाधनेषु क्षितिरूपमग्र्यं रूपं तवाग्र्यं बलवस्सु वायुः मनुष्यरूपं तव राजसेषु मूढेषु सर्वेश्वरपादपोषे दर्पान्वितेष्वच्युतदानवस्त्वं सनस्सु जातश्च विवेकवस्सु रसस्वरूपेण जले स्थितोऽसि गन्धस्वरूपो भवतो धरित्र्यं दृश्यस्वरूपश्च हुताशने त्वं स्पर्शस्वरूपो भगवान् समीरे शब्दात्मकं ते नभसे स्वरूपं मन्तव्यरूपो मनसे प्रभो त्वं बोधव्यरूपश्च विभो त्वमेकः सर्वत्र सर्वेश्वर सर्वभूतः पश्याम तेनाभिसरोजमध्ये ब्रह्माण्डमेतं च हरं भ्रुकोट्यं तत्राश्विनौ कर्णमतौ समस्ता लवस्थितान् बाहुषु लोकपालान् घ्राणे नीलं नेत्रगतौ रवीन्दो जिह्वां च तेनाथ सरस्वतीयं
पादौ धरित्रीं जठरं समस्तां लोकान् हृषीकेश विलोकयामः जङ्घे वियत्पादकराङ्गुलीषु पिशाचरक्षो रगसिद्धसङ्घान् पुंस्त्वे प्रजानां पतिरोष्ठयुग्मे प्रतिष्ठितास्ते क्रतवः समस्ताः सर्वेष्टयस्ते दशनेषु देवा दंष्ट्राशु विद्या भवतश्चतस्रः रोमस्वशेषास्तव देवसङ्घा विद्याधरानाथ कराङ्घ्रिरेखाः साङ्घाः समस्तास्तव देववेदाः समास्थिता बहुषु सन्धिभूताः वराहरूपं धरणीधृतस्ते नृसिंहरूपं च सटाकरालं पश्याम ते वाजिशिरस्तथोच्चैस्त्रिविक्रमेयश्च तवाप्रमेयः अमी समुद्रास्तव देवदेहे मेर्वादयः शैलवरास्तवामी इमाश्च गङ्गा प्रमुखाः स्रवत्यो द्वीपान्यशेषाणि वनानि चैव स्तुवन्ति चैते मुनयस्तवेषा देहे स्थितास्त्वन्महिमानमग्र्यं त्वामीशितारं जयतामनन्तं यज्ञेशमर्चन्ति च यज्विनोमि त्वत्तो न सौम्यं जगतीह किञ्चित् त्वत्तो न रौद्रं च समस्तमूर्ते त्वत्तो न शीतं न च केशभूषणं सर्वस्वरूपातिशयी त्वमेकः प्रसीद सर्वेश्वर सर्वभूता सनातनात्मन् परमेश्वरेश त्वन्मायया मोहितमानसाभिर्यत्ते पराद्धं तदिदं क्षमस्व किं वा पराद्धं तव देव मूढैर्यन्मायया नो हृदयं तथापि पापावशं किं प्रणतार्तिहारिन् मनोहिनो विङ्कलतामुपैति न ते पराद्धं यदि वा पराद्धा मस्माभिरुन्मार्गविवर्तनीभिः तच्छम्यतां सृष्टिकरस्तवैव देवापराधं सृजतो विवेकान् नमो नमस्ते गोविन्द नारायण जनार्दन त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो ततोऽनन्तनमस्तुभ्यं विश्वात्मन् विश्वभावना त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो नमो नमस्ते वैकुण्ठ श्रीवत्साङ्काब्जलोचना वरेण्ययज्ञपुरुष प्रजापालकवामना नमोऽस्तु तेऽब्जनाभाय प्रजापतिकृते हरे त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो संसारार्णवपोताय नमस्तुभ्यमधोक्षज त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो नमः परस्मै श्रीशाय वासुदेवाय वेधसे स्वेच्छया गुणभोक्तृत्वे सर्गान्तस्थितिकारिणे उपसंहर विश्वात्मन् रूपमेतत्समन्ततः वर्धमानं ननो द्रष्टुं समर्थं चक्षुरीश्वर प्रलयाग्निसहस्रस्य समादीप्तिस्तवाच्युत प्रमाणेन दिशो भूमिर्गगनं च समावृतं न विद्मः क्वनु वर्तामो भवान्नैवोपलक्ष्यते सर्वं जगदिहैकस्थं पिण्डितं लक्ष्यामहे किं वर्णयामो रूपं ते किं प्रमाणमिदं हरे माहात्म्यं किन्तु ते देव जिह्वायायन्न गोचरं वक्त्राणामयुतेनापि बुद्धिनामयुतायुतैः गुणानां वर्णनं नाथ तव वक्तुं न शक्यते तदेतद्दर्शितं रूपं प्रसादः परमः कृतः छन्दतो जगतामीश तदेतदुपसंहर शौनक उवाच इत्येवं संस्तुतस्ताभिरप्सरसोभिर्जनार्दनः दिव्यज्ञानोपपन्नानां तासां प्रत्यक्षमीश्वरः विवेश सर्वभूतानि स्वैरंशैर्भूतभावनः अप्सरस ऊचुः पश्यामनादिं तव देवनान्तं न मध्यमव्याकृतरूपपारं
परायणं त्वा जगतामनन्तं नतः स्म नारायणमात्मभूतं महीदिवं वायुजलाग्नयस्त्वं शब्दादिरूपश्च परापरात्मन् त्वत्तो भवत्यच्युत सर्वमेतद् भेदरूपोऽसि विभो त्वमेभिः द्रष्टासि रूपस्य रसस्य वेत्ता श्रोता च शब्दस्य हरे त्वमेकः स्पृष्टा भवान् निःस्पृशवतोऽखिलस्य घ्रातासि गन्धस्य पृथक् शरीरे सुरेषु सर्वेषु न सोऽस्ति कश्चिन् मनुष्यलोके च न सोऽस्ति कश्चित् पश्वादिवर्गे च न सोऽस्ति कश्चित् योनांशभूतस्तव देवदेव ब्रह्माद्युपेन्द्रप्रमुखानि सौम्येश इन्द्राग्निरूपाणि च वीर्यवस्सु रुद्रान्तकादीनि च रौद्रवस्सु रूपेषु रूपाणि तवोत्तमानि समुद्ररूपं तव धैर्यवस्सु तेजस्वी रूपेषु रविस्तथाग्निः शमाधनेषु क्षितिरूपमग्र्यं रूपं तवाग्र्यं बलवस्सु वायुः मनुष्यरूपं तव राजसेषु मूढेषु सर्वेश्वरपादपोषे दर्पान्वितेष्वच्युतदानवस्त्वं सनस्सु जातश्च विवेकवस्सु रसस्वरूपेण जले स्थितोऽसि गन्धस्वरूपो भवतो धरित्र्यं दृश्यस्वरूपश्च हुताशने त्वं स्पर्शस्वरूपो भगवान् समीरे शब्दात्मकं ते नभसे स्वरूपं मन्तव्यरूपो मनसे प्रभो त्वं बोधव्यरूपश्च विभो त्वमेकः सर्वत्र सर्वेश्वर सर्वभूतः पश्याम ते नाभिसरोजमध्ये ब्रह्माण्डमेतं च हरं भ्रुकोट्यं तत्राश्विनौ कर्णमतौ समस्ता लवस्थितान् बाहुषु लोकपालान् घ्राणे नीलं नेत्रगतौ रवीन्दो जिह्वां च तेनाथ सरस्वतीयं पादौ धरित्रीं जठरं समस्तां लोकान् हृषीकेश विलोकयामः जङ्घे वियत्पादकराङ्गुलीषु पिशाचरक्षो रगसिद्धसङ्घान् पुंस्त्वे प्रजानां पतिरोष्ठयुग्मे प्रतिष्ठितास्ते क्रतवः समस्ताः सर्वेष्टयस्ते दशनेषु देवा दंष्ट्राशु विद्या भवतश्च तस्रः रोमस्वशेषास्तव देवसङ्घा विद्याधरानाथ कराङ्घ्रिरेखाः साङ्घाः समस्तास्तव देववेदाः समास्थिता बहुषु सन्धिभूताः वराहरूपं धरणीधृतस्ते नृसिंहरूपं च सटाकरालं पश्याम ते वाजिशिरस्तथोच्चैस्त्रिविक्रमेयश्च तवाप्रमेयः अमी समुद्रास्तव देवदेहे मेर्वादयः शैलवरास्तवामी इमाश्च गङ्गा प्रमुखाः स्रवत्यो द्वीपान्यशेषाणि वनानि चैव स्तुवन्ति चैते मुनयस्तवेश देहे स्थितास्त्वन्महिमानमग्र्यं त्वामीशितारं जयतामनन्तं यज्ञेशमर्चन्ति च यज्विनोमि त्वत्तो न सौम्यं जगतीह किञ्चित् त्वत्तो न रौद्रं च समस्तमूर्ते त्वत्तो न शीतं न च केशभूषणं सर्वस्वरूपातिशयी त्वमेकः प्रसीद सर्वेश्वर सर्वभूता सनातनात्मन् परमेश्वरेश त्वन्मायया मोहितमानसाभिर्यत्ते पराद्धं तदिदं क्षमस्व किं वा पराद्धं तव देव मूढैर्यन्मायया नो हृदयं तथापि पापावशं किं प्रणतार्तिहारिन् मनोहिनो विङ्कलतामुपैति न ते पराद्धं यदि वा पराद्धा मस्माभिरुन्मार्गविवर्तनीभिः तच्छम्यतां सृष्टिकरस्तवैव देवापराधं सृजतो विवेकान् नमो नमस्ते गोविन्द नारायण जनार्दन त्वन्नामस्मरणात् पाप
मशेषं नः प्रणश्यतो ततोऽनन्तनमस्तुभ्यं विश्वात्मन् विश्वभावना त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो नमो नमस्ते वैकुण्ठ श्रीवत्साङ्काब्जलोचना वरेण्ययज्ञपुरुष प्रजापालकवामना नमोऽस्तु तेऽब्जनाभाय प्रजापतिकृते हरे त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो संसारार्णवपोताय नमस्तुभ्यमधोक्षज त्वन्नामस्मरणात् पापमशेषं नः प्रणश्यतो नमः परस्मै श्रीशाय वासुदेवाय वेधसे स्वेच्छया गुणभोक्तृत्वे सर्गान्तस्थितिकारिणे उपसंहर विश्वात्मन् रूपमेतत्समन्ततः वर्धमानं ननो द्रष्टुं समर्थं चक्षुरीश्वर प्रलयाग्निसहस्रस्य समादीप्तिस्तवाच्युत प्रमाणेन दिशो भूमिर्गगनं च समावृतं न विद्मः क्वनु वर्तामो भवान्नैवोपलक्ष्यते सर्वं जगदिहैकस्थं पिण्डितं लक्ष्यामहे किं वर्णयामो रूपं ते किं प्रमाणमिदं हरे माहात्म्यं किन्तु ते देव जिह्वायायन्न गोचरं वक्त्राणामयुतेनापि बुद्धिनामयुतायुतैः गुणानां वर्णनं नाथ तव वक्तुं न शक्यते तदेतद्दर्शितं रूपं प्रसादः परमः कृतः छन्दतो जगतामीश तदेतदुपसंहर शौनक उवाच इत्येवं संस्तुतस्ताभिरप्सरसोभिर्जनार्दनः दिव्यज्ञानोपपन्नानां तासां प्रत्यक्षमीश्वरः विवेश सर्वभूतानि स्वैरंशैर्भूतभावनः श्रीविष्णुधर्मेशो 3अधिकशततमोऽध्यायान्तर्गतम् अप्सरोभिः कृतं नरनारायणस्तोत्रं श्रीनरनारायणार्पणमस्तु। ॐ श्रीनरनारायणाय नमः।